ओम श्री गणेशाय नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। सत्यव्रत क्षेत्र ललाम भूतो बाहासरित्तेरविराजमानः मखि प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्या आत्रेय गोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट निष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम् आत्रेय गोत्रे कजनि प्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततो विजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तरा चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्यैः सुस्वध्वरैरध्वरवेदि विप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोग्रहारो यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व यमप्पयं प्राहणयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपय दीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वान् अपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात् कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बित्यभिधाम्नभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धामनिवर्धमानो दब्रं परं धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधे प्रणीते सुभगेष्वमेधे समुदभवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या
ग्राम समृद्धिं सकलामुपेतु देवः समारा धन संप्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेरविराजमानः मखिप्रकृष्टो ह्यर्षाणि पालै नारायणो यत् विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षा त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट निष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततो विजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्यैः सुस्वध्वरैरध्वरवेदि विप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोग्रहारो यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व यमपयं प्राहणयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वान् अपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात् कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बित्यभिधाम्नभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनिवर्धमानो दभ्रं परं धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधे प्रणीते असुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः
कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूता स्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपेतु देवः समारा धनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेरविराजमानः मखिप्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट निष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततो विजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्यैः सुस्वध्वरैरध्वरवेदि विप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व यमपयं प्राह्णयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वान् अपराधवर्गान् हृद्यै समीक्षस्व सुधा कटाक्षात् कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बित्यभिधाम्नभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः
यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धामनिवर्धमानो दब्रं परं धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधे प्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपेतु देवः समारा धनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेरविराजमानः मखिप्रकृष्टो यर्षाणिपालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे कजनिप्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततो विजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तरा चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्यैः सुस्वध्वरैरध्वरवेदि विप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व यमपयं प्राहणयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः
कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वान् अपराधवर्गान् हृद्यै समीक्षस्व सुधा कटाक्षात् कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बित्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनिवर्धमानो दभ्रं परं धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधे प्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपेतु देवः समारा धनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेरविराजमानः मखिप्रकृष्टो यर्षाणिपालै नारायणो यत् विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे कजनिप्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततो विजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तरा चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्यैः सुस्वध्वरैरध्वरवेदि विप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोग्रहारो यर्षाणिपालै
प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व यमपयं प्राहणयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वान् अपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात् कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छायमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बित्यभिधाम्नभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनिवर्धमानो दभ्रं परं धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधे प्रणीते सुभगेष्वमेधे समुदभवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपेतु देवः समारा धनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाह्ये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेरविराजमानः मखिप्रकृष्टो ह्यर्षाणि पालै नारायणो यत् विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट निष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततो विजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव
काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्यैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्यैः सुस्वध्वरैरध्वरवेदि विप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व यमपयं प्राहणयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वान् अपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात् कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बित्यभिधाम्नभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धामनिवर्धमानो दब्रं परं धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधे प्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षैः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपेतु देवः समारा धनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेरविराजमानः मखिप्रकृष्टो यर्षाणिपालै नारायणो यत् विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट निष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः
विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततो विजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तरा चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्यैः सुस्वध्वरैरध्वरवेदि विप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व यमपयं प्राहणयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात् कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छायमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बित्यभिधाम्नभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धामनिवर्धमानो दब्रं परं धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधे प्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षैः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपेतु देवः समारा धनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेरविराजमानः मखिप्रकृष्टो यर्षाणिपालै नारायणो यत् विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति
अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट निष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम् आत्रेय गोत्रे कजनि प्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततो विजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तरा चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्येः सुस्वध्वरैरध्वरवेदि विप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व यमपयं प्राणयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वान् अपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात् कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बित्यभिधाम्नभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनिवर्धमानो दभ्रं परं धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधे प्रणीते सुभगेष्वमेधे समुदभवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपेतु देवः समारा धनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेरविराजमानः मखिप्रकृष्टो ह्यर्षाणिपालै नारायणो यत् विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः
आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्यां श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टं निष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततो विजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्यैः सुस्वध्वरैरध्वरवेदि विप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व यमपयं प्राहणयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वान् अपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात् कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बित्यभिधाम्नभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धामनिवर्धमानो दब्रं परं धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधे प्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपेतु देवः समारा धनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके
लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेरविराजमानः मखिप्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्या। आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या। श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति। अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र। यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजाद्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततो विजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव। काञ्चोत्तरा चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्यैः सुस्वध्वरैरध्वरवेदि विप्रेः। श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोग्रहारो यर्षाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे। पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व। यमपयं प्राह्णयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि। देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे। कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं। क्षमस्व सर्वान् अपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात्। कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छायमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात्। आराधनं ते नवतां प्रदद्यात्। काञ्चीघटाम्बित्यभिधाम्नभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि। दब्रेतरे धामनिवर्धमानो दब्रं परं धाम समाश्रितोऽसि। अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः। विधे प्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाहः। अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः। कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना। जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि। पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा।
पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपेतु देवः समाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातु। अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेरविराजमानः मखिप्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्या। आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या। श्रीवैष्णवाग्रेसरमाननीया आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति। अस्तोकदिव्याध्वरवेदि भोग्ये जानिग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्ट निष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेयगोत्रे कजनि प्रकृष्टाः द्विजा द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थले चापि विभाति सुस्था ततो विजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव। काञ्चोत्तरा चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल या यजूकैः अत्रन्ववायान्वयविद्वदग्र्यैः सुस्वध्वरैरध्वरवेदि विप्रेः। श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोग्रहारो यर्षाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व। यमपयं प्राहणयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे। कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं। क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्षस्व सुधा कटाक्षात्। कल्याणकुल्यामृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामोज्ज्वलतामुपेयात्। आराधनं ते नवतां प्रदद्यात्। काञ्चीघटाम्बित्यभिधाम्नभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि। दब्रेतरे धामनिवर्धमानो दब्रं परं धाम समाश्रितोऽसि। अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः। विधे प्रणीते असुभगेष्वमेधे समुद्भवन् श्यामलहव्यवाहः।
अस्तोकभोग्याद्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपेतु देवः समारा धनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाह्ये जनिमेत्य सेवा रतेन मावासरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि।